इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् कालनेमिनिः शौरिः शूरः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिः हरिः। कालनेमिनिः इति आद्यं पदं। तत्र कालनेमिः इति कश्चित् असुरः, कालनेमिः इति कश्चित् असुरः, तम् असुरं निहन्ति इत्यत्र नि पूर्वकः अनुधातुः, अनुधातोः क्युबन्त शब्दः, क्युप् प्रत्ययं कृत्वा जायमानः शब्दः कालनेमिनिः इति। एवञ्च कालनेमि नामकम् असुरं निहन्ति इति कालनेमिनिः इति शब्दः। अनेन शब्देन भगवान् स्तूयते। कालनेमिनिघ्ने नमः इति तत्र चतुर्थ्यां रूपं भवति। शौरिः इति तदनन्तरं शूरविक्रान्तौ इति धातोः अच् प्रत्ययः, तेन शूरः इति शब्दो भवति। अयं शूरशब्दः वसुदेवस्य पितुः नामधेयं भवति। शूरस्य अपत्यं शौरिः इति, पौत्रः शौरिः, शूरस्य पौत्रः शौरिः इति लभ्यते। इञ् प्रत्ययः, शौरये नमः। तदनन्तरं शूरः इति, शूरशब्दस्य लोके प्रसिद्ध एव अर्थः विक्रमशाली इति, उत्साहवान् शूरः। अत्रापि पचाद्यच् प्रत्ययः, शूराय नमः। तदनन्तरं शूरजनेश्वरः इति, शूराश्च ये जनाः शूरजनाः, शूराः भवन्ति ये जनाः ते शूरजनाः, तेषां शूरजनानाम् ईश्वरः नियन्ता शूरजनेश्वरः। ईश्वरः ईशधातोः वर्च् प्रत्यये ईश्वरशब्दः इति बहुवारम् उक्तं। शूराणाम् ईश्वरः, शूरजनानाम् ईश्वरः शूरजनेश्वरः इत्येव। शूरजनेश्वराय नमः। अनन्तरं त्रिलोकात्मा इति, तृधातोर्ड्रिप् प्रत्यये त्रयः इति शब्दः। त्रयः इत्यत्र घञन्तशब्दः अयं। लोकः इत्यत्र समुदायः इत्यर्थे लोकशब्दः अत्र प्रयुक्तो वर्तते। एवञ्च त्रयो लोकाः त्रिलोकाः, त्र्यवयवो लोकः त्रिलोकः इत्युक्ते लोकानां त्रयाणां समुदायः इति लभ्यते। त्रिलोकस्य आत्मा इति त्रिलोकात्मा तावदेव। त्रिलोकस्य नियन्ता इत्यपेक्षया कोऽपि अर्थो नास्ति। त्रिलोकात्मा तावदेव वक्तव्यं। त्रिलोकात्मा इति षष्ठीसमासः। अथवा त्रिलोकः आत्मा स्वरूपं यस्य इति भगवतः विराट्पुरुषस्य स्तुत्यर्थं यदि तदनुसारेण व्याख्यानं कर्तव्यं तर्हि त्रिलोकः आत्मा स्वरूपं यस्य त्रिलोकात्मा इति कर्तव्यं। त्रिलोकात्मने नमः। त्रिलोकेशः, अत्रापि तद्वदेव। त्रिलोकस्य ईशः त्रिलोकेशः, त्रिलोकस्य नियन्ता इत्येव, अधिकार्थो नास्ति। त्रिलोकशब्दस्य यदि किञ्चिदिव प्रकारान्तरेण तात्विकम् अर्थम् आदायापि यदि योजनं कर्तव्यं तदपि कर्तुं शक्यते। त्रिलोकेशाय नमः। अनन्तरं केशवः इत्यत्र केशाः इति शब्दः। केशाः अस्य वर्तन्ते इति केशवः। केशशब्देन रश्मयः उच्यन्ते। अंशवो ये प्रकाशन्ते मम ते केशसंज्ञिताः इत्युक्तत्वात् अत्र ये सूर्यचन्द्रादिगताः भगवत्तेजोरूपाः रश्मयः भगवत्केशत्वेन उपमिताः ते वर्तन्ते अस्य इति व्युत्पत्त्या केशवशब्दः भवति। अथवा शवधातुः गच्छति इत्यर्थे भवति केशवते इति केशवः इत्यपि विग्रहो वक्तुं शक्यते। केशवाय नमः। कश्च ईशश्च केशौ तौ अङ्गभूतौ यस्य स्तः सः केशवः इत्यपि अन्यः अर्थो दृश्यते। एवम् अनेके अर्थाः केशशब्दस्य भवन्ति। केशिनः, केशिनामकस्य असुरस्य नाशकः इत्यपि अर्थे केशवशब्दः वर्तते, बहु वर्तते। केशवशब्दस्य अनेके अर्थाः अनेकत्र ईषदीषद् व्युत्पत्तिभेदेन निरूपयितुं शक्यन्ते, निरूपिताः वर्तन्ते। केशवः
केशिः केशिः इत्यत्र कुत्सिताः अस्य इति केशी केशी इति कश्चित् असुरः इनि प्रत्ययः निन्दार्थे तं केशिनं केशिनामकम् असुरं हतवान् इति केशिः अनुधातोः क्विबन्तशब्दः केशिनं हतवान् केशिनः हन्ता इति केशि केशिः इति शब्दः केशिघ्ने नमः इति चतुर्थ्यां भवति अनन्तरं हरिः इति अन्तिमं नाम हरति इति हरिः इमं संसारं हरति इति हरिः हृण्य हरणे इति धातोः इन् प्रत्यये हरिशब्दः जायते संसारं निवर्तयति यः भगवान् सः हरिशब्देन स्तूयते हरये नमः इति चतुर्थ्यां प्रयोक्तव्यम्